नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 33तम श्लोकः अहमत्र पठामि। अथ चेत् त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। अथ श्लोकस्य पदच्छेदः। अथ चेद् त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। अथ श्लोकस्य अन्वयः। अथ धर्म्यम् इमं सङ्ग्रामं त्वं न करिष्यसि चेत् ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। अथ श्लोकस्य सारांशः भवन्तः शृण्वन्तु। हे अर्जुन, यदि धर्मयुद्धात् अस्माद् युद्धात् त्वं प्रतिनिवर्तसे तर्हि तस्माद् स्वधर्मं कीर्तिं च परित्यज्य दुष्कीर्तिं पापं च त्वं सम्पादयेः। धन्यवादः।